CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पञ्चमः पाठः। पृष्ठसङ्ख्या 66। शूराः वयं धीराः वयं। चित्रे एकः शिक्षकः कक्षायामस्ति। द्वौ बालकौ च कक्षायां स्तः। ते सर्वे परस्परं वार्तालापं कुर्वन्ति। एकः बालकः वदति, श्रीमन्, अहम् अद्य शूरा वयं धीरा वयम् इति गीतं श्रुतवान्। शिक्षकः वदति, अस्तु, शोभनम्। अग्रिमे चित्रे बालकः वदति, श्रीमन्, अहमपि एतत् गीतं श्रुतवान्। सुन्दरं गीतम् अस्ति। शिक्षकः वदति, छात्राः, शूरा वयं धीरा वयम्। अत्र वयम् इति शब्दः केषां कृते प्रयुक्तः? सर्वे बालकाः वदन्ति, वयं शब्दः भारतीयानां कृते अस्ति इति चिन्तयामि। अपरः बालकः वदति, श्रीमन्, वयं भारतीयाः शूराः वीराः च स्मः। शिक्षकः वदति, सत्यं, वयं भारतीयाः शूराः वीराः च। एतत् एव सस्वरं मिलित्वा गायामः। पृष्ठसङ्ख्या 67। शूरा वयं धीरा वयं वीरा वयं सुतरां। गुणशालिनो बलशालिनो जयगामिनो नितरां। शूरा वयं धीरा वयं वीरा वयं सुतरां। गुणशालिनो बलशालिनो जयगामिनो नितरां। दृढमानसा गतलालसा प्रियसाहसा सततं। जनसेवका अतिभावुका शुभचिन्तका नियतम्। अत्र प्रथमे चित्रे भारतमातुः चित्रमस्ति। एकत्र एकः सैनिकः च अस्ति। अपरस्मिन् चित्रे एका वृद्धा अस्ति। सा किञ्चित् जलमग्ना अपि अस्ति। द्वे जने तस्याः साहाय्यं कुर्वन्ति। एकत्र च एकः वृद्धः गच्छन् अस्ति। एकः जनः तस्य चलने साहाय्यं करोति। पृष्ठसङ्ख्या 68। धनकामना सुखवासना न च वञ्चना हृदये। ऊर्जस्वला वर्चस्वला अतिनिश्चला विजये। चित्रे केचन बुद्धजनाः सन्ति। दयानन्दः, शङ्कराचार्यमहाभागः, महात्मा बुद्धः, स्वामी विवेकानन्दः च अस्ति। गतभीतयो धृतनीतयो दृढशक्तयो निखिला। यामो वयं समराङ्गणं विजयार्थिनो बाला। अपरस्मिन् चित्रे सुभाषचन्द्र बोसः, रानी लक्ष्मीबाई महाभागा, शिवाजी महाभागः एवञ्च भगत सिंहः अस्ति। पृष्ठसङ्ख्या 69। जगदीश हे परमेश हे सकलेश हे भगवन्। जयमङ्गलं परमोज्ज्वलं नो देहि परमात्मन्। चित्रे प्रातः वेला अस्ति। केचन जनाः सूर्यदेवं नमस्कुर्वन्ति। समुद्रस्य तटः च अस्ति। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। नितरां, सुतरां, अत्यधिक रूप से, अबंडेंटली,
रिक्तस्थानं दृढमानसाः दृढचित्ताः दृढमनवाले डिटरमाइंड रिक्तस्थानं गतलालसाः लोभरहिताः लालचरहित विदाउट ग्रीड रिक्तस्थानं प्रियसाहसाः साहसयुक्ताः साहसी ब्रेव रिक्तस्थानं नियतं निश्चितं निश्चित सर्टेनली ऑब्लिक डेफिनेटली रिक्तस्थानं ऊर्जस्वलाः स्फूर्तियुक्ताः फुर्तीले एनर्जेटिक रिक्तस्थानं वर्चस्वलाः तेजोयुक्ताः तेजस्वी रेडिएंट रिक्तस्थानं अतिनिश्चलाः अविचलिताः दृढ़निर्णय वाले डिटरमाइंड रिक्तस्थानं शूराः वीराः पराक्रमी ब्रेव रिक्तस्थानं पृष्ठ संख्या 70 शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु गतभीतयः भीतिरहिताः भयरहित फेयरलेस रिक्तस्थानं धृतनीतयः नीतिम् आचरन्तः नीतिमान् राइटस रिक्तस्थानं दृढ़शक्तयः शक्तियुक्ताः शक्तिमान् पावरफुल रिक्तस्थानं निखिलाः समग्राः संपूर्ण ऑल रिक्तस्थानं यामः गच्छामः जाते जाती हैं वी आर गोइंग रिक्तस्थानं समरांगणम युद्धक्षेत्रम युद्ध का मैदान बैटलफील्ड रिक्तस्थानं विजयार्थिनः विजयम इच्छन्तः विजय चाहने वाले दोज हु वांट विक्ट्री रिक्तस्थानं सकलेश सर्वेषाम् ईश सभी के ईश सुप्रीम गॉड रिक्तस्थानं परमोज्ज्वलम अत्यंतं प्रकाशमानं परम उज्ज्वल एक्सट्रीमली ब्राइट रिक्तस्थानं नः अस्मान् हमें अस रिक्तस्थानं देहि यच्छ दीजिए गिव रिक्तस्थानं गीतस्य भावार्थः वयं सर्वे भारतीयाः शूराः वीराः धैर्यशालिनः च स्मः सर्वे गुणशालिनः बलशालिनः विजेतारः च स्मः वयं दृढसङ्कल्पयुक्ताः लोभरहिताः साहसयुक्ताः च स्मः वयं सर्वे भारतवासिनः उत्तमभावेन जनानां सेवां सर्वेषां शुभचिन्तनं च कुर्मः अस्माकं हृदये धनस्य अधिककामनाः सुखस्य विषये वासना कपटभावना च न सन्ति तेजोयुक्ताः वयं भारतीयाः ऊर्जापूर्वकं दृढतया च कार्यं कुर्मः वयं भारतीयाः निर्भयाः दृढशक्त्या च युक्ताः युद्धक्षेत्रे सर्वदा नीतिपूर्वकं विजयम् इच्छामः अतः इयं प्रार्थना अस्ति यत् हे संसारस्य स्वामिन् हे परमेश हे सकलेश हे भगवन् भवान् अस्माकं कृते सर्वेषु कार्येषु उज्ज्वलं शुभं च विजयं प्रयच्छतु इति पृष्ठ संख्या 170 अवधेयांशः रामः सः सीता देवालयः पीतः बलशालिनः इति एतानि पदानि नामपदानि सन्ति रामः इति पदस्य मूलमस्ति राम नामपदस्य मूलरूपं प्रातिपदिकम् इति कथ्यते अधः विद्यमाने कोष्ठके प्रातिपदिकस्य प्रथमा विभक्तेः रूपाणि पठन्तु तद् तालिका रिक्तस्थानं एकवचनं द्विवचनं बहुवचनं पुल्लिङ्गं सः तौ ते स्त्रीलिङ्गं सा ते ताः नपुंसकलिङ्गं तत् ते तानि एतद् तालिका रिक्तस्थानं एकवचनं द्विवचनं बहुवचनं पुल्लिङ्गं एषः एतौ
एते। स्त्रीलिङ्गम् एषा एते एताः। नपुंसकलिङ्गम् एतत् एते एतानि। अस्मत् तालिका रिक्तस्थानम् एकवचनं द्विवचनं बहुवचनं। त्रिषु लिङ्गेषु समानरूपाणि अहम् आवां वयम्। युष्मत् तालिका रिक्तस्थानम् एकवचनं द्विवचनं बहुवचनं। त्रिषु लिङ्गेषु समानरूपाणि त्वं युवां यूयम्। पृष्ठसङ्ख्या 270। वयम् अभ्यासं कुर्मः। संख्या 1। एतत् सम्पूर्णं गीतं सस्वरं गायन्तु, लिखन्तु, कण्ठस्थं च कुर्वन्तु। 2। पाठस्य आधारेण प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क शूराः के। ख वयं कीदृशमानसाः स्मः। ग वयं कीदृशचिन्तकाः स्मः। घ वयं कुत्र अतिनिश्चलाः स्मः। ङ वयं विजयार्थिनः कुत्र यामः। 3। उदाहरणानुसारम् अधोलिखितानां पदानां वचनपरिवर्तनं कुर्वन्तु। क शूराः वयं बराबर शूरः अहम्। वीराः वयं बराबर रिक्तस्थानं। ख रिक्तस्थानं बराबर बलशालिनः। रिक्तस्थानं बराबर जयगामिनः। ग दृढमानसाः बराबर रिक्तस्थानं। प्रियसाहसाः बराबर रिक्तस्थानं। घ रिक्तस्थानं बराबर अतिभावुकाः। शुभचिन्तकाः बराबर रिक्तस्थानं। ङ धनकामना बराबर रिक्तस्थानं। वञ्चना बराबर रिक्तस्थानं। च रिक्तस्थानं बराबर वर्चस्वलाः। रिक्तस्थानं बराबर अतिनिश्चलाः। 4। क स्तम्भेन सह ख स्तम्भस्य उचितं मेलनं कृत्वा रिक्तस्थाने लिखन्तु। तालिका क ख क गतभीतयो धृतनीतयो। ख यामो वयं समराङ्गणं। ग जगदीश हे परमेश हे। घ जयमङ्गलं परमोज्ज्वलम्। ङ जनसेवका अतिभावुकाः। च ऊर्जस्वला वर्चस्वला। ख शुभचिन्तका नियतं। सकलेश हे भगवन् विजयार्थिनो बालाः। दृढशक्तयो निखिलाः नो देहि परमात्मन् अतिनिश्चला विजये। क तालिकायां क भागस्य गतभीतयो धृतनीतयो इत्यस्य मेलनं ख तालिकायां दृढशक्तयो निखिला इत्यनेन सह भवति। उदाहरणं गतभीतयो धृतनीतयो दृढशक्तयो निखिलाः। इत्थमेव सर्वे प्रभागाः स्वयमेव पूरणीयाः। पृष्ठसङ्ख्या 370। संख्या 5। उदाहरणानुसारम् अधोलिखितानां पदानां वचनपरिवर्तनं कुर्वन्तु। तालिका एकवचनं बहुवचनं यथा शूरः शूराः। क धीरः रिक्तस्थानं। ख रिक्तस्थानं वीराः। ग जनसेवकः बराबर रिक्तस्थानं। घ रिक्तस्थानं बराबर धनकामनाः। ङ निखिलः बराबर रिक्तस्थानं। च रिक्तस्थानं बराबर बालाः। सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। संख्या 6। उदाहरणं दृष्ट्वा अधोलिखितानि पदानि परस्परं संयोज्य वाक्यानि रचयन्तु। तालिका क छात्रः। ख छात्रौ। ग छात्राः। घ अहं। ङ आवां। च वयं। छ त्वं। ज युवां। झ यूयम्। तालिका ख पठामि पठसि पठति पठन्ति पठतः पठथ पठतः पठामः पठावः। उदाहरणरूपेण छात्रः ख तालिकायां पठति इति शब्देन सह योजनीयः। उदाहरणमस्ति छात्रः पठति। एवमेव
सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। संख्या 7 कोष्ठकात् उचितं पदं स्वीकृत्य रिक्तस्थाने लिखन्तु। यथा तद् स्त्रीलिंगं प्रथमा विभक्तिः एकवचनं बराबर रिक्तस्थानं कोष्ठकः एषा ऑब्लिक अहम ऑब्लिक सा। एतेषु त्रिषु अस्य उत्तरमस्ति सा। तर्हि सा इति रिक्तस्थाने लिखितमस्ति। एवमेव क अस्मत् प्रथमा विभक्तिः एकवचनं बराबर रिक्तस्थानं कोष्ठके सन्ति वयम् अथवा त्वम् अथवा अहम्। ख युष्मद् प्रथमा विभक्तिः द्विवचनं बराबर रिक्तस्थानं कोष्ठकं त्वम् अथवा सः अथवा युवाम्। एषु त्रिषु एकं पदं चित्वा रिक्तस्थाने लिखन्तु। ग तत् पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनं बराबर रिक्तस्थानं कोष्ठकम् एषः अथवा ते अथवा सा। अत्र एकं पदं चित्वा रिक्तस्थाने लिखन्तु। पृष्ठसंख्या 74। घ एतद् नपुंसकलिङ्गं प्रथमा विभक्तिः बहुवचनं बराबर कोष्ठकम् एतानि अथवा वयम् अथवा तत्। अत्र एकं पदं चित्वा रिक्तस्थाने लिखन्तु। ङ एतद् स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं बराबर रिक्तस्थानं कोष्ठकम् अहम् अथवा एषा अथवा एतत्। च तत् स्त्रीलिङ्गं प्रथमा विभक्तिः द्विवचनं बराबर रिक्तस्थानं कोष्ठकं ते अथवा अहम् अथवा एषा। अत्र एकं पदं चित्वा रिक्तस्थाने लिखन्तु। संख्या 8 उदाहरणम् अनुसृत्य उचितेन पदेन रिक्तस्थानं पूरयन्तु। यथा नायिका नृत्यति कोष्ठकं नृत् क बालकः रिक्तस्थानं कोष्ठकं लिख। ख छात्रौ रिक्तस्थानं कोष्ठकं क्रीड। ग अहं रिक्तस्थानं कोष्ठकं गच्छ। घ कविः रिक्तस्थानं कोष्ठकं पश्य। ङ महिलाः रिक्तस्थानं कोष्ठकं वद। च देवाः रिक्तस्थानं कोष्ठकम् आगच्छ। छ फलानि रिक्तस्थानं कोष्ठकं पत्। ज गृहिण्यः कोष्ठकं रिक्तस्थानं उपविश। उचित क्रियापदानि रिक्तस्थाने लिखन्तु। योग्यता विस्तरः 1 गीतस्य रचनाकारः। अस्य गीतस्य रचनाकारः श्रीधरः भास्करः वर्णेकरः अस्ति। एषः सुप्रसिद्धः आधुनिकः कवि अस्ति। वर्णेकर महोदयस्य जन्म महाराष्ट्रराज्ये नागपुरनगरे अभवत्। एषः अनेकानि काव्यानि नाटकानि गीतानि च रचितवान्। वर्णेकर महोदयः राष्ट्रपतिपुरस्कारेण अपि सम्मानितः अस्ति। 2 अधोलिखितानि शब्दरूपाणि पठन्तु अवगच्छन्तु स्मरन्तु च। तालिका शब्दः एकवचनं द्विवचनं बहुवचनं। शूर शूरः शूरौ शूराः। बाल बालः बालौ बालाः। धीर धीरः धीरौ धीराः। जनसेवक जनसेवकः जनसेवकौ जनसेवकाः। शुभचिन्तक शुभचिन्तकः शुभचिन्तकौ शुभचिन्तकाः। पृष्ठसंख्या 75। निखिल निखिलः निखिलौ निखिलाः। कामना कामना कामने कामनाः। वासना वासना वासने वासनाः। वञ्चना वञ्चना वञ्चने वञ्चनाः। 3 महापुरुषाणां राष्ट्रनायकानां च चित्राणि अधः सन्ति। रिपीट एते शूराः वीराः धीराः च आसन्। गीते लिखितान् सर्वान् भावान् एतेषां महापुरुषाणां जीवने वयं पश्यामः। प्रथमं चित्रमस्ति शङ्कराचार्यः। द्वितीयं शिवाजी महाराजः। तृतीयं चित्रं
स्वामी दयानन्दः सरस्वती। चतुर्थं चित्रं मदनमोहनः मालवीयः। पञ्चमं चित्रं राज्ञी लक्ष्मीबाई। षष्ठचित्रं स्वामी विवेकानन्दः। सप्तमं चित्रं महर्षि अरविन्दः। अष्टमं चित्रं सुभाषचन्द्रः बोसः। नवमं चित्रं APJ अब्दुलः कलामः। रिपीट। पृष्ठसङ्ख्या 76। 4. एतत्स्तोत्रं ध्यानेन पठन्तु, अवगच्छन्तु, स्मरन्तु च। भारतवर्षस्य केषाञ्चन धीराणां वीराणां कासाञ्चन वीराङ्गनानां च नामोल्लेखः अधोदत्तेषु श्लोकेषु अस्ति। एतान् श्लोकान् सस्वरं गायन्तु, स्मरन्तु च। अरुन्धत्यनुसूया च सावित्री जानकी सती द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च प्रणम्याः मातृदेवताः। अगस्त्यः कम्बुकौण्डिन्यौ राजेन्द्रश्चोलवंशजः अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान् रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थोऽरविन्दश्च विवेकानन्द उद्यशाः। परियोजनाकार्यं संख्या 1। अधः प्रदत्तेषु महापुरुषेषु एकस्य लघुजीवनवृत्तं लिखन्तु। स्वामी विवेकानन्दः अथवा शिवाजिः अथवा राणाप्रतापः। संख्या 2। अस्मिन् पाठे प्रयुक्तानां प्रथमाविभक्तेः बहुवचनान्तपदानां सङ्ग्रहणं कुर्वन्तु। 10 शब्दानां वाक्ये प्रयोगमपि कुर्वन्तु। संख्या 3। अन्यत् संस्कृतदेशभक्तिगीतम् अन्विष्य तस्य सामूहिकं वाचनं कुर्वन्तु। पञ्चमः पाठः समाप्तः। वाचनस्वरः डॉक्टर चंचल कुमारी। ध्वन्याङ्कनं मंजू कुमारी। निर्माणसहयोगः कुसुमलता। निर्देशनम् एवं निर्माणं विमलेश चौधरी। एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।